जलग्रहैरनुपमैः कामादिभङ्गाकुले नानाविभ्रमदुर्भ्रमे मितभयस्तोमादिफेनोत्कटे दुःखोत्कृष्टविषे समुद्धर गुरो मामग्नरूपम् सदा। राघवेन्द्र गुरुस्तोत्रम् यः पठेद्भक्तिपूर्वकम् तस्य कुष्ठादिरोगाणाम् निवृत्तिस्त्वरया भवेत्। अन्धोऽपि दिव्यदृष्टिः स्यादेडमूकोऽपि वाक्पतिः। पूर्णायुः पूर्णसम्पत्तिस्तोत्रस्यास्य जपाद्भवेत्। यः पिबेज्जलमेतेन स्तोत्रेणैवाभिमन्त्रितम् तस्य कुक्षिगता दोषाः सर्वे नश्यन्ति तत्क्षणात्। यद्बृन्द।